ओं नमः शिवाय शिवाष्टकम् प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नाथनाथं सदानन्दभाजं भवद्भव्यभूतेश्वरं भूतनाधं शिवं शङ्करं शम्भुमिसानमीडे मी गळेरुण्डमालं तनोसर्पजालं महाकालकालं गणेशादिपालम् जटाजूटगङ्गोत्तरङ्गैर्विशालं शिवं शङ्करं शम्भुमे मी सानमीडे मण्डनं मण्डयन्तं महामण्डलं भस्मभूषाधरन्तम् अनादिं ह्यपारं महामोहमारं शिवं शङ्करं शम्भुमे मी निवासं महाट्टाट्टहासं महापापनाशं सदा सुप्रकाशम् उमेशं गणेशं गिरीशं महेशं शिवं शङ्करं शम्भुमिसानमीडे गिरीन्द्रात्मजा सङ्ग्रहीतार्धगेहं गिरौ संस्थितं सर्वदा पन्नगेहम् परब्रह्मब्रह्मादिभिर्वन्द्यमानं शिवं शङ्करं शम्भुमे सानमीडे कपालं त्रिशूलं कराभ्यां दधानं पदां भोजनं रायकामं दधानम् बलिवर्दयानां सुराणां प्रधानं शिवं शङ्करं शम्भुमे सानमीडे शरश्चन्द्रगात्रं गणानन्दपात्रं त्रिनेत्रं पवित्रं धनेशस्यमित्रम् अपन्नाकळत्रं सदा सच्चरित्रं शिवं शङ्करं शम्भुमि हरं सर्पहारं चिताभूविहारं भवं वेदसारं सदा निर्विकारम् श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुमिसानमीडे स्थवं यः प्रभाते नरः पटे सर्वदा भर्गभावानुरक्तम् सपुत्रं धनं धान्यमित्रं कलत्रं विचित्रै समाराज्य मोक्षं प्रयाति ओ नमः शिवाय